सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः उत्तरायणः ग्रीष्मऋतुः ज्येष्ठमासस्य शुक्लपक्षषष्ठीतिथिः सौरवासरश्च जुगाब्द अष्टाविंशत्यधिक एकपञ्चाशत्शतं विक्रमसंवत् त्रयोऽशीत्यधिक 2000 जून् मासस्य 20 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ବେଦର କର୍ମ ସେହିପରି ବିଭିନ୍ନ ଫଳ ଅନୁସରି ଅଶ୍ୱମେଧରେ ସ୍ୱର୍ଗ ପ୍ରାପ୍ତି, ପୁତ୍ରେଷ୍ଟି ଯଜ୍ଞରେ ସନ୍ତତି, ଐଶ୍ୱର୍ଯ୍ୟ ଲାଭ ଅନାହତେ, କହନ୍ତି ସଦା ପୁରୋହିତେ।